सौन्दर्यलहरी। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलस्पन्दितुमपि। अतस्त्वामाराध्या हरिहरविरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथम् अकृतपुण्यः प्रभवति। तनीयां सम्पांसुं तव चरणपङ्केरुहभवं विरिञ्चि सञ्चिन्वन् विरचयति लोकानविकलं। वहत्वेनं शौरिः कथमपि सहस्रेण शिरसा हरसंक्षुद्यैनं भजति बसितोद्धूलनविधिम्। अविद्यानाम् अन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्यस्तबक मकरन्दश्रुतिझरी दरिद्राणां चिन्तामणिगुणनिका जन्मजलधौनिमग्नानां दंष्ट्रामुररिपुवरहस्य भवति। त्वदन्यः पाणिभ्याम् अभयवरदो दैवतगणः त्वमेका नैवासि प्रकटित वराभीत्यभिनया। भयात्रातुं दातुं फलमपि च वाञ्छासमधिकं शरण्ये लोकानां तव हि चरणौ एव निपुणौ। हरिस्त्वामाराध्य प्रणतजनसौभाग्यजननी पुरा नारी भूत्वा पुररिपुमपि क्षोभमनयत्। स्मरोऽपि त्वां नत्वा रतिनयनलेह्येन वपुषा मुनीनामप्यन्तः प्रभवति मोहाय महता। धनुः पुष्पं मौर्वी मधुकरमयी पञ्चविशिखाः वसन्तः सामन्तो मलयमरुत् आयोधनरतः। तथाप्येकः सर्वं हिमगिरिसुते कामपि कृपामपाङ्गाते लब्ध्वा जगदिदम् अनङ्गो विजयते। कुणत्काञ्चीदमा करिकलभ कुम्भस्तननता परीक्षीणा मध्ये परिणत शरश्चन्द्रवदना धनुर्बाणान् पाशं श्रेणिमपि दधाना करतलैः पुरस्तादास्ताम्नः पुरमथितुराहो पुरुषिका। सुधासिन्धोर्मध्ये सुरविटपिवाटी परिवृते मणिद्वीपे नीपोपवनवति चिन्तामणिगृहे शिवाकारे मञ्चे परमशिवपर्यङ्कनिलयां भजन्ति त्वां धन्याः कतिचन चिदानन्दलहरीं। महिमूलाधारे कमपि मणिपूरे हुतवहं स्थितं स्वाधिष्ठाने हृदि मरुतम् आकाशमुपरि मनोऽपि भ्रूमध्ये सकलमपि भित्त्वा कुलपतं
सहस्रारे पद्मे सहरहसि पत्या विहरसे सुधाधरसरैः चरणयुगलान्तर्विगलितैः प्रपञ्चं सिञ्चन्ति पुनरपि रसाम्नायमहसः अवाप्य स्वां भूमिं भुजगनिभम् अध्युष्टवलयं स्वमात्मानं कृत्वा स्वपिषि कुलकुण्डे कुहरिणी चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नभिः शम्भो नवभिरपि मूलप्रकृतिभिः चतुश्चत्वारिंशत् वसुदल कलाश्रत्रिवलय त्रिरेकाभिः सार्धं तव शरणकोणः परिणतः त्वदीयं सौन्दर्यं तुहिनगिरिकन्ये तुलयितुं कवीन्द्राः कल्पन्ते कथमपि विरिञ्चि प्रभृतयः यदा लौकौत्सुक्यात् अमरललना यान्ति मनसा तपोभिर्दुष्प्रापमपि गिरिशसायुज्य पदवीं नरं वर्षीयांसं नयनविरसं नर्मसुजडं तवापाङ्गलोके पतितम् अनुधावन्ति शतशः गलद्वेणीबन्धः कुचकलशविश्रस्तसिचया हठात् त्रुट्यत्काञ्च्यः विगलितदुकूला युवतयः क्षितौ 150 द्विसमधिकपञ्चाशत् उदके हुताशे 62 चतुरधिकपञ्चाशत् अनिले दिवि 230 मनसि च 64 मयूखास्तेषामपि उपरि तव पादाम्बुजयुगम् शरज्योत्स्ना शुद्धां शशियुतजटाजूटमकुटां वरत्रासत्राण स्फटिकघुटिका पुस्तककरां सकृन्नत्वा नत्वा कथमिव सतां सन्निदधते मधुक्षीरद्राक्ष मधुरिमधुरिणाः पणितयः कवीन्द्राणां चेतकमलवनबालातपरुचिं भजन्ते ये सन्तः कतिचिदरुणामेव भवतीं विरिञ्चि प्रेयस्याः तरुणतर शृङ्गारलहरी गभीराभिर्वाग्भिः विदधति सतां रञ्जनममी सवित्रीभिर्वाचां शशिमणिशिलाभङ्गरुचिभिः वशिन्याद्याभिस्त्वां सहजननी संचिन्तयति यः सकर्ता काव्यानां भवति महतां भङ्गिरुचिभिः वचोभिः वाग्देवी वदनकमलामोद मधुरैः तनुश्चायाभिस्ते तरुणतरणि श्रीसरणिभिः दिवं सर्वामुर्वीम् अरुणिमनिमग्नां स्मरति यः
भवन्त्यस्य त्रस्यद्वनहरिणशालीन नयनः सहोर्वश्य वश्य कति कति न गीर्वाण गणिका मुखं बिन्दुं कृत्वा कुचयुगम् अधस्तस्य तदधः हरार्धं ध्यायेत्यो हरमहिषिते मन्मथकलाम् ससद्यः संक्षोभं नयति वनिता इत्यतिलघु त्रिलोकीमभ्याशु भ्रमयति रवीन्दुस्तनयुगाम् किरन्तीम् अङ्गेभ्यः किरणनिकुरुम्ब अमृतरसं हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः ससर्पाणां दर्पं शमयति शकुन्तलाधिप इव ज्वरप्लुष्टा दृष्ट्या सुखयति सुधाधार सिरया तटिल्लेकातन्वीं तापनशशिवैश्वानरमयीं निषण्णां षण्णामपि उपरि कमलानां तव कलां महापद्माटव्यां मृदितमलमायेन मनसा महान्तः पश्यन्तः ददति परमाह्लादलहरीं भवानि त्वं दासे मयि वीतरदृष्टिं सकरुणाम् इति स्तोतं वाञ्छन् कथयति भवानि त्वम् इति यः तदेव त्वं तस्मै दिशसि निजसयुज्य पदवीं मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनिराजितपदाम् त्वया हृत्वा वामं वपुरपरितृप्तेन मनसा शरीरार्धं शम्भोः अपरमपि शङ्के हृतमभूत् यदेतत्त्वद्रूपं सकलम् अरुणाभं त्रिनयनं कुचाभ्यमानं रं कुटिलशशिचूडालमकुटम् जगत्सूते दाता हरिरवति रुद्रः क्षपयते तिरस्कुर्वन्येतत् स्वमपि वपुरीशस्तिरयति सदा पूर्व सर्वं तदिदमनुगृह्णाति च शिवः तवाज्ञामालम्ब्य क्षणचलितयोः भ्रूलतिकयोः त्रयाणां देवानां त्रिगुणजनितानां तव शिवे भवेत् पूजा पूजा तव चरणयोर्या विरचिता तथा हि त्वत्पादोद्वहन मणिपीठस्य निकटे स्थिता ह्येते शश्वन् मुकुलितकरोत्तं स मकुटः विरिञ्चिः पञ्चत्वं व्रजति हरिराप्नोति विरतिं विनाशं कीनाश भजति धनदो याति निधनं वितन्द्री माहेन्द्री विततिरपि सम्मीलितदृशा महासंहारेऽस्मिन् विहरति सति त्वत्पतिरसौ जपो जल्पशिल्पं सकलमपि मुद्रा विरचना गतिः प्रादक्षिण्यक्रमणम् आसनादि
आहुतिविधि प्रणाम संवेशः सुखमखिलमात्मार्पणदृश सपर्यापर्यायस्तव भवतु यन्मे विलसितं सुधामप्यास्वाद्य प्रतिभय जरा मृत्युहरिणीं निपद्यन्ते विश्वे विधिशतमखाद्या दिविशद करालं यत्क्ष्वेलं कबलितवतः कालकलना न शम्भोस्तन्मूलं तव जननि ताटङ्कमहिमा किरीटं वैरिञ्चं परिहर पुरः कैटभविदः कठोरे कोटीरे स्खलसि जहि जम्भारि मकुटं प्रणम्रे श्वेतेषु प्रसवमुपयातस्य भवनं भवस्याभ्युत्थाने तव परिजनोक्तिः विजयते स्वदेहोद्भूताभिः गृणिभिरणिमाध्याभिरभितः निषेव्ये नित्ये त्वाम् अहम् इति सदा भावयति यः किमाश्चर्यं तस्य त्रिनयन समृद्धिं त्रिणयतः महासंवर्ताग्निः विरचयति नीराजनविधिम् चतुष्षष्ट्या तन्त्रैः सकलम् अतिसन्धाय भुवनं स्थितत्तत्तत्सिद्धि प्रसव परतन्त्रैः पशुपतिः पुनस्त्वं निर्बन्धात् अखिल पुरुषार्थैकघटना स्वतन्त्रं ते तन्त्रं क्षितितलम् अवातितरदिदम् शिवशक्तिकामः क्षितिरथ रविशीतकिरणः स्मरोऽहं सशक्रः तदनु च परामारहरयः अमीहृल्लेखाभिः तिसृभिः अवसानेषु घटिताः भजन्ते वर्णास्ते तव जननी नामावयवता स्मरं योनिं लक्ष्मीं त्रितयमिदमादौ तव मनोः निधायैके नित्ये निरवधि महाभोगरसिकाः भजन्ति त्वां चिन्तामणिगुणनिबद्धाक्षवलयाः शिवाग्नौ जुह्वन्तः सुरभिघृत धाराहुतिशतैः शरीरं त्वं शम्भोः शशिमिहिरवक्षोरुहयुगं तवात्मानं मन्ये भगवति नवात्मानमनघम् अतः शेषशेषित्ययम् उभयसाधारणतया स्थितसम्बन्धो वां समरस परानन्दपरयोः मनस्त्वं व्योमत्वं मरुदसि मरुत्सारथिरसि त्वमापस्त्वं भूमिः त्वयि परिणतायां नहि परं त्वमेव स्वात्मानं परिणमयितुं विश्ववपुषा चिदानन्दाकारं शिवयुवति भावेन बिभृशे तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भुं वन्दे
परिमिलितपार्श्वं परचिता यमाराध्यं भक्त्या रविशशिशुचीनाम् अविषये निरालोके अलोके निवसति हि बालोकभुवने विशुद्धौ ते शुद्धस्फटिकविशदं व्योमजनकं शिवं सेवे देवीमपि शिवसमानं व्यवसितां ययो कान्त्यायान्त्या शशिकिरणसारूप्य सरणेः विधूतान्तर्ध्वान्ता विलसति चकोरीव जगति समुन्मीलत्संवित् कमलमकरन्दैकरसिकं भजेऽहं सद्वन्द्वं किमपि महतां मानसचरं यदा लापादट्टादश गुणितविद्या परिणति यदा दत्ते दोषात् गुणमखिलमध्यपयैव तव स्वाधिष्ठाने हुतवहमधिष्ठाय निरतं तमीदे संवर्तं जननि महतीं तां च समयां यदा लोके लोकान् दहति महति क्रोधकलिते दयार्द्रया दृष्टिः शिशिरमुपचारं रचयति तटित्वन्तं शक्त्या तिमिरपरिपन्थि स्फुरणया स्फुरन्नानारत्नाभरण परिणद्धेन्द्रधनुषं तव श्याममेघं कमपि मणिपूरैकशरणं निषेवे वर्षन्तं हरमिहिरतप्तं त्रिभुवनम् तवाधारे मूले सहसमयया लास्यपरया नवात्मानं मन्ये नवरसमहाताण्डवनटम् उभाभ्यामेताभ्याम् उदयविधिम् उद्दिश्य दयया सनाताभ्यां जज्ञे जनक जननी मत् जगदिदं